Namaste. We'll chant this Mangalam. एनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसाम् विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नम् तस्मै पाणिनये नमः। तस्मै पाणिनये नमः। नमस्सभायै। गतकक्षायाम् अस्माभिः पाणिनीय शिक्षा विषये प्रस्तावना दृष्टा। तत्र सर्वप्रथमं शास्त्रस्य प्रयोजनं किम् इति ज्ञातं। शास्त्रं विना अपि जनाः सुखिनः भवन्ति, धनं सम्पाद्य कीर्तिं नेम फेम इत्यादिकं सम्पाद्य ते चिन्तयन्ति वयं सुखिनः, किन्तु अन्ततो गत्वा ते सुखिनः अथवा आनन्दिनः भवन्ति वा चेत् अन्यैः साधनैः कृतकर्मैः प्राप्तं कर्मजफलैः प्राप्तं यद्यद् भवति तत्सर्वम् अनित्यत्वात् तत्तः नित्यं सुखं प्राप्तुम् अथवा नित्यानन्दं प्राप्तुं न शक्यते केनापि। इति कृत्वा तस्य नित्यानन्दस्य परमानन्दस्वरूपस्य उपदेशं केन भवति इति चेत् शास्त्रं तत्र उपदेशकर्तृरूपेण विद्यमानं भवति। शास्त्रं ब्रह्मणः विषये अथवा अस्माकं धर्म विषये, धर्म नाम अत्र अपरः धर्मः अस्माकं ड्यूटीस्, धर्म शब्देन रिस्पान्सिबिलिटीस् ड्यूटीस् इति उच्यते। ब्रह्म जिज्ञासमानानां प्रमाणं परमं श्रुतिः इति मया उक्तं। यदि कोऽपि स्वात्मानं ज्ञातुम् इच्छति, स्वात्मानं ज्ञातुं तत्र शास्त्रं मुख्यं भवति। तथैव धर्म जिज्ञासमानानां प्रमाणं परमं श्रुतिः इति मया उक्तं। यस्य धर्म ज्ञातुं, ड्यूटीस् ज्ञातुं, रिस्पान्सिबिलिटीस् ज्ञातुम् इच्छा अस्ति तस्य कृते अपि शास्त्रम् एव परमं प्रमाणं वर्तते। किं नाम शास्त्रम्? शास्त्रस्य कः अर्थः? शास्त्रशब्दस्य अर्थः कः इति चेत् अर्थद्वयं मया उक्तं। शासनात् शास्त्रम् अथवा शासनात् त्रायते इति शास्त्रम्, that which protects by instructing our duties, that is called shastra. Another definition we saw, shamsana trayate iti shastram, that by which we get the knowledge of Parabrahma. So by giving knowledge, the granthas, the shastra, the scriptures protect us. Now, Vedas are the main shastras or main grantha in our Bharatiya Jnana Parampara. What does Vedas mean? Vedas mean the collection of knowledge. You seek any knowledge, you will get from Vedas. Right? What is the meaning of the word Veda or Veda? Vidyate anena iti Veda. So whatever would be subject matter, the subject matter is known by which that text, that grantha is called Vedas, and they are apaurushaya, etc. We have seen their subject matter. The subject matter of Vedas is dharma, duties, and Brahma, the supreme self. These two are the subject matter of the Vedas. If the Vedas are focusing on dharma part, then that is called karma kanda or upasana kanda. If that Vedas, the particular portion of Veda is focusing on Brahma part, that is called Jnana Kanda or Upanishad, that we have seen. Then we started looking at the Vedangas. Why Vedangas were created? Basically to protect Vedas
all six kind of Vedangas were created. Anga Shabda I had elaborated. Anga is nothing but upakaraka, that which become helpful to protect or to understand Vedas. Angyante नाम न्यायन्ते अमिभिः एतैः इति अंगानि इति व्याख्या मया प्रदत्ता। कस्मात् इति चेत् वेदाः दुरूहाः स्वरूपेण वेदाः बृहत् वर्तन्ते इति कृत्वा तेषां स्वरूपं ज्ञातुं तान् वेदान् ज्ञातुं तत्र वेदांगानि उपकारकाणि भवन्ति। कति वेदांगानि सन्ति? षड् वेदांगानि। तेषां नामानि शिक्षा, कल्प, व्याकरणं, छन्दस्, ज्योतिषं, निरुक्तम् इति वेदांगानि षड् वेदांगानि सन्ति। शिक्षा नाम किम्? शिक्षा शास्त्रम् अथवा शिक्षा अंगं किं करोति? वेदानां मंत्राणाम् अथवा वेदेषु विद्यमानानां मंत्राणाम् उच्चारणं कथं कर्तव्यम् अथवा वर्णानाम् उच्चारणं कथं कर्तव्यम्, शब्दानाम् उच्चारणं कथं कर्तव्यम्, वेदेषु विद्यमानानां पदानाम् उच्चारणं कथं कर्तव्यम्, तेषां विषये मार्गदर्शकः ग्रन्थः नाम शिक्षा ग्रन्थः। शिक्षा ग्रन्थः जातः। कल्पः नाम किं? वेदानां वेदेषु यज्ञ विषये उच्यते। यज्ञं कर्तुं तत्र कश्चन विधिः भवति, कीदृशी वेदी भवेत् इत्यादिकं सर्वं ज्ञातुं कल्पग्रन्थः उपयुक्तः भवति। शिक्षाकल्प। व्याकरणं। व्याकरणस्य मुख्य प्रयोजनं किं? व्याकरणमपि वेदं रक्षति। कथं रक्षति? वेदार्थ ज्ञानेन रक्षति। वेदार्थ ज्ञानं केन अवगन्तुं शक्यते? यदि भवन्तः प्रकृतिं जानन्ति, पदानि जानन्ति, तत् प्रकृति प्रत्यय रूपं ज्ञानम् उपदिश्य तस्य अर्थम् अवगन्तुं व्याकरणशास्त्रं तत्र सहायकं भवति, उपकारकं भवति इति कृत्वा व्याकरणमपि मुख्यम्। ततः वैदिकपदानां व्युत्पत्तिः कदाचित् प्रदर्शनीया भवति। यथा रामस्य उत्पत्तिं दर्शयितुं वयं वदामः रमन्ते योगिनः यस्मिन् इति रामः। रम इति धातोः इदं रूपं निर्मीयते, राम इति रूपं। तद्वत् वेदेषु विद्यमानानां पदानां रूपं कथं निर्मातव्यम् इति चेत् तत्र निरुक्तग्रन्थः उपयुक्तः भवति। ततः वेदमन्त्राणां स्मरणं सुलभतया भवेत्, सरलं भवेत्, सुखं भवेत्, अनायासेन भवेत्। तत् कथं शक्यते इति चेत् तत्र पर्टिकुलर् मीटर् यदि वर्तते, छन्दः, वृत्तम् इत्यादिकं यदि भवति चेत् तत् सुलभतया, यथा अस्माभिः मृदुलमुकुन्दः पठितः, षष्ठीविभक्तेः सर्वाण्यपि रूपाणि ज्ञातुं कष्टाय, क्लेशाय, किन्तु यदि मृदुलमुकुन्द इति गीतं भवन्तः पठन्ति चेत् तत्र सर्वेपि शब्दाः तेषां षष्ठीविभक्तिरूपाणि भवन्तः स्मर्तुं पारयन्ति। तथैव यदि किञ्चित् गीतमाध्यमेन पाठ्यते, वृत्तमाध्यमेन किञ्चित् पाठ्यते अथवा छन्दमाध्यमेन किञ्चित् पठ्यते, तत्सर्वं स्मर्तुं सुलभं भवति। चेत् छन्दः इति वेदाङ्गस्य किं प्रयोजनं? ये वेदाः छन्दो निबद्धाः सन्ति तेषाम् उच्चारणं, तेषां गायनं कथं करणीयं तद्विषयकं सहायकम् उपकारकं छन्दः इति प्रकरणं भवति, इति ग्रन्थः भवति। ततः यज्ञकरणवेलायां वेदस्य मुख्यभागः कर्मकाण्डः उपासनाकाण्डः इति उच्यते पूर्वमीमांसकैः। तत्र कस्मिन् काले कः यज्ञः कर्तव्यः, तस्य कृते उचितः कालः कः, उचितः देशः कः, एतत् सर्वं ज्ञातुं ज्योतिषशास्त्रं साहाय्यम् आचरति। कस्मिन् संवत्सरे, कस्मिन् तिथौ, कस्मिन् मासे, कस्मिन् नक्षत्रे एतत् सर्वं ज्ञातव्यं, ततः यज्ञः कर्तव्यः भवति। एतत् सर्वं ज्ञातुं सहायकं किं शास्त्रं किम् इति चेत् तत्र सहायकं शास्त्रं भवति ज्योतिषम् इति कृत्वा षडाङ्गानाम् उपयोगः वेदस्य अर्थम् अवगन्तुं, वेदस्य उच्चारणं कर्तुं,
वेदस्य यज्ञविषयके ज्ञानं प्राप्तुं तेषां व्युत्पत्ति इत्यादिकं सर्वं ज्ञातुं षडाङ्गानाम् उपयोगः भवति। तद्वत् अस्माभिः एतदपि पठितं कि अयं वेदः पुरुषस्वरूपः वर्तते। तस्य मुखं भवति व्याकरणं। तस्य उपरिष्टात् अधः गच्छामि। तस्य मुखमस्ति व्याकरणं, तस्य घ्राणं वर्तते शिक्षाशास्त्रं, तस्य श्रोत्रं किं वर्तते, तस्य चक्षुः किम् उच्यते, तस्य चक्षुः भवति ज्योतिषं, तस्य श्रोत्रं भवति निरुक्तं, तस्य हस्तौ भवतः कल्पः, कल्पग्रन्थः। तस्य पादौ वर्तेते छन्दः इति तस्य शिक्षाग्रन्थस्य अस्माभिः निरूपणं दृष्टम्। अधुना स्लैड् शेर् करोमि। वेदपुरुषः दृष्टः। गतकक्षायां तत्र एकः टाइपो आसीत् श्लोकमध्ये। अत्र छन्दः पादौ तु वेदस्य हस्तौ इति भवेत्। मया हस्तः इति लिखितम् आसीत् अथवा हस्तो इति कदाचित् लिखितम् आसीत्, दोषः आसीत् तत्र। हस्तौ हस्तद्वयम् अस्ति इति कृत्वा हस्तौ इति लेखनीयम्। हस्तौ कल्पोतपच्यते, ज्योतिषामयनं चक्षुः, निरुक्तं श्रोत्रमुच्यते, शिक्षाघ्राणं तु वेदस्य, मुखं व्याकरणं स्मृतं, तस्मात् साङ्गमधीत्येव ब्रह्मलोके महीयते। एतत् सर्वम् अस्माभिः ज्ञातं पठितम्। अधुना अग्रिमः विषयः वर्तते पाणिनीय शिक्षा। शिक्षा इत्यस्य कः उपयोगः? वर्णानाम् अविधततया उच्चारणं ज्ञातुम् अस्माभिः शिक्षाग्रन्थः पठ्यते। नाम अकारः, तस्य उच्चारणस्थानं किं, तस्य प्रयत्नः कः, तद्वत् सर्वेषां वर्णानाम् उच्चारणं, तेषां प्रयत्नः, तेषाम् उच्चारणस्थानम् इत्यादिकं सर्वं ज्ञातव्यं भवति। तद् ज्ञातुम् अत्र उपयोगी शास्त्रं किम् इति चेत् शिक्षाशास्त्रम्। शिक्षाशास्त्राणि बहूनि सन्ति। तत्रापि पाणिनीयशिक्षां वयं पठिष्यामः। किमर्थं पाणिनीयशिक्षा इति उच्यते? पाणिनी सम्बन्धिनी शिक्षा वर्तते, तेन कृतम् इदम् अस्ति इति कृत्वा पाणिनीयशिक्षा इति उच्यते। ठीक है। अस्मिन् ग्रन्थे किं किं पठिष्यामः? वयं स्वरूपं ज्ञास्यामः। वर्णानां स्वरूपं कीदृशं भवति, तेषां भेदाः, वर्णानां भेदाः, तान् भेदान् वयं ज्ञास्यामः। वर्ण उच्चारण विशेषाः के भवन्ति, कथम् उदात्तत्वं, कथम् अनुदात्तत्वम् इत्यादिकं सर्वम् अनेन ग्रन्थेन ज्ञास्यते। उच्चारण विधौ केवलं पाणिनीय शिक्षा एव नास्ति। तत्र आगमशास्त्रं, संगीतशास्त्रम्, आयुर्वेदशास्त्रम् अथवा न्याय इत्यादीनि ग्रन्थानि अपि बहूनि सन्ति। तत्र तत्र स्थाने स्थाने वर्णानाम् उच्चारण विषये, वर्णानां भेद विषये सर्वं तत्र उच्यते। अस्तु, अधुना प्रकृतम् अनुसरामि। अस्य पाणिनीय शिक्षा ग्रन्थस्य प्रथमः श्लोकः अस्ति अयम्। अहम् एकवारं पठामि। अथ शिक्षां प्रवक्ष्यामि पाणिनीयमतं यथा, शास्त्रानुपूर्वं तद्विद्यात् यथोक्तं लोकवेदयोः। अयं प्रथमः श्लोकः। अत्र पाणिनीय शिक्षा अधुना आरभ्यते। मया एकस्यां कक्षायाम् अन्वय विषये पाठितमस्ति। अन्वयानां प्रकाराः अथवा अन्वयस्य प्रकारद्वयं वर्तते। प्रथमः अन्वयः दण्डान्वयः, द्वितीयः अन्वयः खण्डान्वयः। यदि भवन्तः स्मरन्ति चेत् उचितम्। अथवा यथा ग्रन्थः अग्रे प्रसरति, यथा अग्रे अयं ग्रन्थः गच्छति, तथा तथा भवन्तः खण्डान्वयमपि अवगच्छन्तु। दण्डान्वयः मया तु प्रदत्तः एव। दण्डान्वयमध्ये किं भवति?
कर्ता भवति, गौणकर्म गौणक्रिया भवति, मुख्यकर्म मुख्यकर्म मुख्यक्रिया भवति। तद अनुसारं तत्र यः वाच्यार्थः सः वाच्यार्थः साक्षात् प्रदीयते। अधुना मया अस्य ग्रन्थस्य अस्य श्लोकस्य अन्वयः प्रदत्तः। तस्मिन् अन्वये खण्डान्वयः अस्ति वा दण्डान्वयः अस्ति ज्ञातुं शक्यते। अयं दण्डान्वयः, दण्डवत् सरलः वर्तते इति कृत्वा अयं दण्डान्वयः। खण्डान्वये किं भवति? खण्डान्वये तत्र प्रतिज्ञावाक्यं किम्? प्रतिज्ञावाक्यम् अनुसृत्य प्रश्नोत्तरमाध्यमेन यद् अर्थः अवगम्यते सः खण्डान्वयः इति उच्यते। अत्र तु वयं दण्डान्वयं फॉलो कुर्मः। व्याख्यानवेलायाम् अहं खण्डान्वयस्य उपयोगं करोमि। अस्तु, अन्वयः कः? अथ नौ पाणिनीयं मतं यथा शिक्षां प्रवक्ष्यामि तत् यथोक्तं लोकवेदयोः शास्त्रानुपूर्वं विद्यात्। प्रतिज्ञावाक्यं एतत्तु सरलमस्ति। अथ पाणिनीयमतं नाम शिक्षाशास्त्रं प्रवक्ष्यामि। ऐ एम् गोइङ्ग् टु एक्सप्लेन् द शिक्षाशास्त्रं which is पाणिनीयं मतं। According to Paniniya Mata, I am going to explain Shiksha Shastram. Tat yathoktam vidya tat Paniniya Shiksham अथवा तत् इत्यनेन तां पाणिनीय विद्याम् इति वक्तुं शक्यते। अथवा तत् पाणिनीयं मतं यथा उक्तं तथैव विद्यात्। We shall understand the Paniniya Matam, Paniniya Shiksha, as he had explained. And Kidrisham Vidyat, Shastranu Vidyat, Shastram Anusrutya Vayam Nyatum Parayamah. तथैव लोकवेदयोः पाणिनीयं मतं कीदृशं वर्तते, पाणिनीय शिक्षा कीदृशी वर्तते इति चेत् लोकवेदयोः, लोक इति शब्देन लौकिक विषये नाम लौकिकशास्त्रं ग्रामर विषये। ग्रामर लौकिकमपि भवति वैदिकमपि भवति। व्याकरणं लौकिकव्याकरणं वैदिकव्याकरणम्। अधुना लोके वर्णानाम् उच्चारणं कथं भवति, वेदे वर्णानाम् उच्चारणं कथं भवति तद् ज्ञातुम् अयं ग्रन्थः उपयोगी भविष्यति इति अर्थः। श्लोकार्थः ज्ञातः। श्लोकार्थे यदि कश्चन नाम पदम् अवगतं न स्यात् चेत् वदन्तु। अग्रे अथ इति शब्दस्य अर्थः भवति नौ। अथ इति शब्दस्य अर्थः भवति इदानीम्, अधुना। भीत्वा ओके। अथ शब्दस्य अर्थः भवति इदानीं, सम्प्रति, अधुना इत्यादिकम्। अत्र आनन्तर्यार्थम् इति उक्तम्। अनन्तरं नाम आफ्टर् वाट्। कस्य अनन्तरम् इति चेत् यदा जिज्ञासुना प्रश्नः क्रियते, ओहो भो गुरो अस्य वर्णस्य उच्चारणं कथं भवेत् इति प्रश्ने कृते सति तत्र अथ इति शब्दस्य प्रयोगं कर्तुं शक्यते। नाम किं? देयर माइट बी सम स्टूडेंट who is asking a question, oh Guru, oh Panini ji, what what is the special about this particular letter or the particular varna? So then Panini ji might have started this shastram saying that all kind of lokik ucharanam, Vedic ucharanam of varnas. So basically, Atha means there might be some student who might have asked a question, and to answer his question, the Panini ji is starting the Shiksha Grantha. Okay? Or there is another word also for there is another meaning of Atha Shabda, which is Mangalyarthe. Mangalyam means it is a kind of Mangalam. Atha Shabda is a Mangalvachak Shabda. What is the pramanam for that? Pramanam is Omkar
अथ शब्दश्च द्वावेतौ ब्रह्मणः पुरा कंठौ भीत्वा बहिर्यातौ तस्मात् मांगलिकौ उभौ. द ओंकार शब्द एंड अथ शब्द, द बोथ आर मंगलवाचक. ठीक है, दोनों भी शब्द मंगलवाचक हैं. क्यों? क्योंकि ब्रह्मा जी ने जब तपस किया और तपस करने के बाद उनका पहला शब्द यदि कौन सा आया, वो है ओंकार अथवा अथ. कोई बोलते हैं ओंकार शब्द बाहर आया, कोई बोलते हैं अथ शब्द बाहर आया. तो दोनों भी कंठम भित्वा बहिर्यातौ ब्रह्मणः पुरा ब्रह्मणः कंठम भीत्वा बहिर्यातौ इति कृत्वा ओंकार शब्दः अपि मांगलिकः, अथ शब्दः अपि मांगलिकः. अथौ अथ मांगलिकौ उभौ, बोथ वर्ड्स आर, तस्मात् मांगलिकौ उभौ, बोथ वर्ड्स आर मंगल. सो by using अथ शब्द, Paniniya ji is doing Mangalacharanam. Basically, what is Mangalacharanam? I had explained this Mangalam also in some long back, I think in Raghuvamsha or somewhere. Yes. So basically, there are three types of Mangala: Vastu Nirdesh Rupa Mangala, Namaskara Rupa Mangala, and Ashirvada Rupa Mangalam. So here, by using Atha Shabda, here he hasn't done any, particularly Namaskar Rupa Mangalam or Sunirdesh Rupa Mangalam or Ashirvada Rupa Mangalam. But by using Atha Shabda, almost he has done the Mangalam. Or even we can say by Vastu Nirdesha, what he is going to do. Atha Shiksham Pravakshami. The Shiksha Grantha is Vastu and he is explaining about that Vastu. Na? So it is going to be Vastu Nirdesha Rupa Mangalam. Okay. Anantaram. अथ शब्दस्य शास्त्राध्ययने विघ्नानि मा भवेयुः इति कृत्वा मंगलम क्रियते. अथ शब्देन तत्र whatever work I am going to write, whatever work I am going to present, there should not be any vighna. To remove that kind of obstacles, vignas, is using atha shabda. So I have explained the atha shabda. Now let's move towards शास्त्रानुपूर्वम तत्पाणिनीयम मतम विद्यात्. व्हाट इज शास्त्रानुपूर्वम? लोके वेदे च गुरु शिष्य मुखात् ज्ञानम भवति. मीन्स व्हाट? इन आर लौकिक परंपरा एंड द वैदिक परंपरा, द टीचर एंड स्टूडेंट, they go through some text, the guru explains some text or some grantha, and student comes to know about all the details about that particular grantha. Through guru and shishya, through that parampara, the knowledge is passed. Right? So basically, the students are receiving knowledge from guru by oral tradition. ठीक है, मौखिक परंपरा से सब नॉलेज प्राप्त ही है. तो वो चाहे वर्ण विषय हो, चाहे वेद विषय हो, चाहे धर्म विषय हो. तद्वत् उच्चारणाभ्यासापि आवश्यकः भवति. लोके एवं आसीत् इति पाणिनिना उक्तम्. So basically what Panini is going to do, Panini ji has observed all the Laukik Parampara as well as Vedika Parampara. And after understanding their particular ideas or the Ucharanam, Sthanam and all the things, he has presented in the form of Grantha. तो जो भी अब तक जितनी भी परंपरा थी गुरु और शिष्य परंपरा, उन गुरु शिष्य परंपराओं में उस परंपरा में कैसे उच्चारण किया जाता है, वैदिक परंपरा में कैसे उच्चारण उन वर्णों का किया जाता है, दोनों का डिफरेंस, दोनों में साम्य वैषम्य, इसका विचार इस ग्रंथ में किया है, इस ग्रंथ में करने वाले. तो लोके कथम वर्णानाम उच्चारणम भवति, वेदे कथम वर्णानाम उच्चारणम भवति, तद्वत् अत्र अस्मिन् ग्रन्थे विचारः लभ्यते. नाम अयं ग्रन्थः तद् विषयं ज्ञातुं द्वारं भवति. पाणिनीयवर्यः तत्र द्वारोद्घाटकः अस्ति.
तस्मिन् ग्रन्थे तत्परम्परायां सः अस्मान् प्रवेशयति. सः he is leading us towards that grantha now. So if you have a question, okay, why we need a Panini Shiksha for that? We will come to know through our Guru Parampara only. If Guru is saying A is called A and it is from, Kantha, Kantha Uchcharan Sanam is Kantha. Why do we need Panini Shiksha? Guru Mukha Janimah. इति अस्ति चेत् पाणिनीयशिक्षायाः किं प्रयोजनम्? पाणिनीयशिक्षायाः प्रयोजनं ज्ञातुम् अग्रिमः श्लोकः ज्ञातव्यः वर्तते. अग्रिमः श्लोकः कः? Now let's move towards. So previous shloka is clear, right? Any doubt regarding first shloka? If you have doubt, you can ask. Otherwise, we will continue. Understood. Okay, let's move next. प्रसिद्धमपि प्रसिद्धमपि शब्दार्थम् अविज्ञातमबुद्धिभिः पुनर्व्यक्तीकरिष्यामि वाच उच्चारणे विधिम्. प्रसिद्धम अपि शब्दार्थम् अविज्ञातम् अबुद्धिभिः पुनर्व्यक्तीकरिष्यामि वाचः उच्चारणे विधिम्. So now the prayojana is being explained by Panini. Now let's look at the अन्वय. शब्दार्थम, शब्दस्य अर्थम अथवा शब्दानाम अर्थः शब्दार्थः. शब्दार्थम कीदृशं शब्दार्थम? प्रसिद्धं शब्दार्थम. Even though shabda and shabdasya artha is famous, but people like us have not understood how to pronounce those particular words. What is the logic behind that? Abuddhivihi avijñatam. Even though shabdartham is famous, but avijñatam, it is unknown. Unknown by whom? Abuddhivihi. Which samasa is this? We have studied samasa prakarana so elaborately. So shabdasya Naya Tatpurush. Abuddhivihi you are talking about? Huh. Okay, let's go by word. Shabdartham. षष्ठी तत्पुरुष समास. शब्दस्य अथवा शब्दानाम अर्थः शब्दार्थः अम शब्दार्थम. ओके. अबुद्धिभिः अत्र कः समासः? अव्ययभाव समासः. अव्ययभावकतं रूपं डिक्लेरेशन् तु वर्तते खलु तत्र अव्ययभावः न भवति. नय तत्पुरुष अबुद्धि इति नय तत्पुरुषः भवितुमर्हति, किन्तु अत्र सः नास्ति. चेत् कः? अबुद्धि इति शब्देन अबुद्धिभिः इति शब्देन किम् उच्यते पाणिनिना? सर बहुव्रीहि समास. बहुव्रीहि समास नाम न विद्यते बुद्धिः येषाम् अबुद्धयः तैः अबुद्धिभिः अविज्ञातं तैः न ज्ञातम् इति अर्थः. Those people now अबुद्धि इसका अर्थ होगा अज्ञानी लोग, जिनको वर्णों के उच्चारण के बारे में पता नहीं. हमें तो पता है, हमने गुरु मुख से पढ़ा है, लेकिन पाणिनि बोलते हैं अतः पुनः वाचः उच्चारणे विधिं व्यक्तीकरिष्यामि. They know, but they know little bit. Many words, many letters we don't know. Like we know Laukika Shabda, but we don't know Vaidika Shabdas, right? Vaidik Varna. So regarding that Vaidik Varna, we are Ajnani, we are Abuddhi, we are Abuddhayah. So we haven't understood regarding Prasiddham Api Shabdartham, even though that is famous, well known in Vedic structure, in the Vedic language, in the Vedic, Grantha. But if we haven't understood, then this Paniniya Shiksha is made for us
Now the Sadhan Chatushtaya will be clear. Who is the adhikari of this grantha? A people who have not understood the Laukika Ucharanam of Varnas, or if they know the Vedic Laukika Ucharanam, and if they don't know the Vedic Ucharanam of Varnas, then they are the adhikari of this grantha. Even though Shabdartha is famous, but if that is not understood by people, then those people are the adhikari of this grantha. Adhikari is clear. Vishaya is Yes, yes, prayojanam is clear. Sambandha is. yes. So again, adhikari is person who wants to understand Laukika and Vedic Ucharanam. Second, adhikari Vishaya. Vishaya is the Varnanam Ucharanam, Shabdartham. Punaha Vyakti Karishyami. He says all the letters, that is the Vishaya. Varnanam Jnanam is the Vishaya. Prayojanam, same Prayojanam. And Sambandha, there is a Sambandha between Grantha, Adhikari, Vishaya, etc. etc. Okay, now let's understand word by word. Shabdartham, Prasiddham Shabdartham api अबुद्धिभिः अविज्ञातम न ज्ञातम इति अविज्ञातम. अतः that's why पुनः वाचः उच्चारणे विधिं व्यक्तीकरिष्यामि. I will व्यक्तकरण I will explain. Let's say use the word explain. I will explain the vidhi of pronunciation or the pronouncing vak. Vak means vani. Okay, so now let's see. लोके यद्यपि उच्चारण विधिः गुरुतः ज्ञायते, पुनश्च बुद्धिमन्तः वर्णोच्चारण काले स्वयं अनुभवेन किं जानन्ति. नाम किं, there are people like us, we understand the a I I U U by Guru Mukha. We have studied from Gurus. There are also some people who understand by in the base or in the on their own. There are some people, buddhimantaha, they understand varna ucharan, but there are some rare people, they don't get chance to study from Guru, they don't understand by their own. So now this text is made for them. Nama a I U ru इत्यादिकं सर्वाणां वर्णानां विषये तेषां कथं उत्पद्यते, नाम तेषाम् उत्पादनं कथं जातं, तेषाम् उच्चारण स्थानम् इत्यादिकं किं, तत्सम्बद्धं सर्वं विधिम् अनेन किं भविष्यति, ज्ञास्यते. किन्तु ये अस्मत्सदृशाः प्रतिभाहीनाः सन्ति, तेषां कृते तु शब्दाय नाम शब्दज्ञानाय इदं शिक्षावचनं व्यक्तीकरिष्यामि. So I will explain the शिक्षावचनं, शब्दज्ञानं. वाचः नाम किं, वचसाम् उच्चारण प्रकारं, विधिं नाम किं, रीतिं अहं किं करिष्यामि, व्यक्तीकरिष्यामि. So this is the प्रतिज्ञा वाक्य. Now based on this प्रतिज्ञा वाक्य you can do खंडान्वय. पुनः वाचः उच्चारणे विधिं व्यक्तीकरिष्यामि इति प्रतिज्ञावाक्यं. तदनुसारं भवन्तः अधुना तत्सर्वं खण्डान्वयः भवन्तः कुर्वन्तु. वाचः नाम किं, वाचः अत्र वाक्यरूपेण ज्ञातुं शक्यते. वाचं नाम वाक्यम् इति. वाक्यानि तु अनेकानि भवन्ति, वाक्येषु पदानि अपि अनेकानि भवन्ति इति कृत्वा तेषां वाक्यानां पदानां वा मूलभूतवर्णाः यदि ज्ञायन्ते, वर्णानां ज्ञानेन पदज्ञानं भविष्यति, पदानां ज्ञानेन वाक्यज्ञानं भविष्यति. इति कृत्वा वाचः उच्चारणे विधिं व्यक्तीकरिष्यामि. यद्यपि वाचम् इति शब्दम् उक्तं, तथापि वाच इति शब्देन वर्ण इति अपि स्वीकर्तुं शक्यते. क्रमेण ज्ञातव्यं. वर्णज्ञानेन पदज्ञानं भवति, पदज्ञानेन वाक्यज्ञानं भवति. इति कृत्वा पाणिनिना साक्षात् वाक्यविधिं व्यक्तीकरिष्यामि इति उक्तम्, अथवा वाचः उच्चारणे विधिं व्यक्तीकरिष्यामि इति उक्तम्. अत्र स्पष्टं सर्वं.
प्रश्नाः सन्ति चेत् पृच्छन्तु। स्पष्टमस्ति। स्पष्टमस्ति। स्पष्टम्। अग्रेसरं चेत् प्रतिज्ञा संजाता, प्रतिज्ञा कृता, प्रतिज्ञां कृत्वा अधुना वर्णानां स्वरूपम् उच्यते, कीदृशाः वर्णाः भवन्ति इति। त्रिषष्टिश्चतुष्षष्टिर्वा वर्णाः शम्भुमते मताः, प्राकृते संस्कृते चापि स्वयं प्रोक्तः स्वयं भुवा। त्रिषष्टिः चतुष्षष्टिः वा वर्णाः शम्भुमते मताः, प्राकृते संस्कृते च अपि स्वयं प्रोक्ताः स्वयं भुवा इति पदच्छेदः। अधुना अन्वयः। प्राकृते, प्राकृते नाम लौकिके, संस्कृते, प्राकृत in the sense regional languages like Marathi, Hindi, etc., or the others also. Sanskrit language, okay, in Prakrit language and in Sanskrit language. Chapi. Trishashtihi नाम 63. 63. चतुष्षष्टिः नाम 64. वा वर्णाः शंभुमते मताः. According to Shambhu, in the sense Bhagwan Shankar, there are 63 letters or 64 letters. How 63 or 64 will be clearer in coming shloka. This is according to Bhagwan Shankar. And same thing is explained by Swayambhuva in the by Manu. Swayam Prokta Swayambhuva. Swayambhuva can be taken as Brahma. Okay. So according to Bhagwan Shankar, there are 63 or 64 letters. Why it is called 63? Either it should be 63 or 64. There would be one letter which will have the Vaikalpic two forms. Like Vru Swara is a Rasva and Pluta Swara. So basically, if you consider only Rasva, some of the Vidwan, they consider Vru as Rasva Vru. And if you count that, it will be 63. If you count Pluta, Pluta Vru also, then it will be 64. So this is according to Shambhu, Shankara, and same thing is explained by Swayam Prokta, Swayam Bhuva. Even Swayam Bhuva, in the sense Brahma, has explained the same thing. He has followed the Shambhu Matam. Now, what is called Varna? What is called Akshara? What is called Pada? What is called Vakyam? Some portion I have already covered while learning Karaka Prakarana. Okay. So, but we'll do a little bit if we get time. There is only 1 minute. I will explain Varna Shabda only. Varnyante Vyaktam Dhvanyante iti Varna. What is Varna? Spashtataya Ucharyante iti Varna. In the sense, you will say if there is a particular dhvani, it is also called Varna, particular dhvani. Then